नमः गोविंदेति हस्तं प्रक्षाल्य अथ शान्तिपाठं पठित्वा ॐ भद्राङ्कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिव्यसे महिदेवहितं जदायुः शतबिन्दुशरदो अन्तिदेवा जत्रा नश्चक्राजरसन्तनूनाम् पुत्रासो जत्र पितरो भवन्ति मानो मध्यारीरिखतायुर्गन्धोः द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिः जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः शांति शांति सुशांतिर्भवतु श्रीमन्महागणाधि द्वादशादि गणेभ्यो नमः विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरः सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये।